यस्याय च देव्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च अपगल्भाय च नमो धरण्याय च उद्धर्याय च नमः सोऽभ्याय च प्रतिशर्याय च नमो याम्याय च क्षेम्याय च नमो य विद्महे मयूरवाहनाय तन्नो स्कन्दः प्रचोदयात्। वेल्मुरुगனுக்கு அரோகரா. प्रियाय च तप्याय च नमो वाक्याय च रेष्म्याय च नमो वास्तव्याय च वास्तुनाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे भगाय च दूर।